श्रीवादि प्रेक्षक महाशैलो स्वागतं श्री ललिताष्टोत्तर शतनामावलि ॐ रजताचल शृङ्गाग्र मध्यस्थायै महावंश पावनाय शङ्करार्धाङ्गसौन्दर्यशरीरायै नमः ॐ ॐ महा। महातिशयसौन्दर्यलावण्यायै नमः महा। ॐ शशाङ्कशेखरप्राणवल्लभायै नमः सदा पञ्चदशात्मिकस्वरूपायै नमः ॐ वज्रमाणिक्यकटकिरीटाय नमः ॐ कस्तूरीतिलकोल्लासिनिटलायै नमः ॐ भस्मरेकाङ्कितलसन्मस्तकायै नमः कचाम्बोरुहदलोचनाय नमः ॐ शरच्चाम्पेयपुष्पाभनासिकायै लसत्काञ्चनताटङ्कयुगलायै नमः ॐ सङ्काशकपोलायै नमः ताम्बूलपूरितस्मेरवदनायै नमः ॐ सुपक्वदाडिमीभीजरदनायै नमः ॐ कम्बुपूगसमर्च्छाय कन्धराय नमः ॐ स्थूलमुक्ताफलोदारसुहारायै नमः गिरीशभद्रमाङ्गळ्यमङ्गलायै नमः ॐ पद्मपाशाङ्कुशलसत्कराब्जायै नमः ॐ पद्मकैरवमन्दारसुमालिन्यै नमः म्भयुग्माभसुकुचायै नमः ॐ रमणीयचतुर्बाहुसंयुक्तायै नमः ॐ कनकाङ्गदकेयूरभूषितायै नमः ॐ बृहत्सौवर्णसौन्दर्यवसनायै नमः सौभाग्यजातशृङ्गारमध्यमायै नमः ॐ दिव्यभूषणसन्दोहरञ्जितायै नमः ॐ पारिजातगुणाधिक्यपदाब्जायै नमः ॐ सुपद्मरागसङ्काशचरणाय नमः कामकोटिमहापद्मपीठस्थाय नमः ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः ॐ विराजितायै नमः ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमः भूतालिङ्गनोद्भूतपुलकाङ्ग्यै नमः ॐ अनङ्गजनकापाङ्गवीक्षणायै नमः ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः ॐ शचीमुख्यामरवधूसेवितायै नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलायै नमः ॐ अमृतादिमहाशक्तिसंवृतायै नमः ॐ एकातपत्रसाम्राज्यदायिकायै नमः ॐ सनकादिसमाराध्यपादुकायै नमः देवर्षविस्तूयमानवैभवायै नमः ॐ कलशोद्भवदूर्वासपूजितायै नमः ॐ मत्तेभवक्त्रषड्वक्रवत्सलायै नमः ॐ चक्रराजमहायन्त्रमध्यवर्तिन्यै नमः चितग्निकुण्डसम्भूतसौदेहायै नमः ॐ शशाङ्कण्डसंयुक्तमकुटाय नमः ॐ मत्तहंसवधूमन्दगमनायै नमः ॐ वन्दारुजनसन्दोहवन्दितायै नमः अन्तर्मुखजनानन्दफलदायै नमः ॐ पतिव्रताङ्गनाभीष्टफलदायै नमः ॐ अव्याजकरुणापूरपूरितायै नमः ॐ नितान्तसच्चिदानन्दसंयुक्ताय नमः सहस्रसूर्यसंयुक्तप्रकाशाय नमः ॐ रत्नचिन्तामणिगृहमध्यस्थायै हानिवृद्धिगुणाधिक्यरहितायै नमः ॐ महापद्माटवीमध्यनिवासायै नमः जाग्रत्स्वप्नसुषुप्तीनां साक्षिभूत्यै नमः ॐ महापापौघपानां विनाशिन्यै नमः ॐ दुष्टभीतिमहाभीतिभञ्जनायै नमः ॐ समस्तदेवदनुजप्रेरकायै नमः समस्तहृदयाम्भोजनिलयायै नमः ॐ अनाहतमहापद्ममन्दिराय नमः ॐ सहस्रारसरोजातवासितायै नमः ॐ पुनरावृत्तिरहितपुरस्थायै नमः वाणी गायत्री सावित्री सन्नुतायै नमः ॐ रमाभूमिसुताराध्यपदाब्जायै नमः ॐ लोपामुद्रार्चितश्रीमच्चरणाय नमः सहस्ररतिसौन्दर्यशरीराय नमः ॐ भावनामात्रसन्तुष्टहृदयायै नमः ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः ॐ श्रीलोचनकृतोल्लासफलदायै नमः श्रीसुधाब्धिमणिद्वीपमद्यगायै नमः ॐ दक्षाध्वरविनिर्भेदसादगायै नमः ॐ श्रीनाथसोदरीभूतशोभितायै नमः सर्वोपाधिविनिर्मुक्तचैतन्याय नमः ॐ नामपारायणाभीष्टफलदायै नमः ॐ सृष्टिस्थितिरोधानसङ्कल्पायै नमः ॐ अनाद्यन्तस्वयंभूतदिव्यमूर्त्यै नमः भक्तहंसपरिमुख्यवियोगायै नमः ॐ मातृमण्डलसंयुक्तललितायै नमः ॐ भण्डदैत्यमहासत्त्वनाशनायै नमः ॐ क्रूरभण्डशिरच्छेदनिपुणायै नमः सुखदायै नमः ॐ चण्डमुण्डनिशुम्भादिकण्डनाय नमः रक्ताक्षरक्तजिह्वादिशिक्षणायै नमः अब्रकेशमहोत्साहकारणायै नमः ॐ महेशयुक्तनटनतत्पदायै नमः ॐ निजभर्तृमुखाम्बोजचिन्तनायै नमः ॐ वृषभध्वजविज्ञानभावनाय नमः जन्ममृत्युजरारोगभञ्जनाय नमः ॐ विधेयमुक्तविज्ञानसिद्धिदायै नमः ॐ कामक्रोधादिषड्वर्गनाशनायै नमः ॐ राजराजार्चितपदसरोजायै नमः न्तसंसिद्धसुतत्वाय नमः ॐ वीरभक्तविज्ञाननिधानायै नमः ॐ अशेषदुष्टधनुजसूदनाय नमः साक्षाचिद्दक्षिणामूर्तिमनोज्ञायै नमः ॐ हयमेधाग्रसम्पूज्यमहिम्ने नमः ॐ दक्षप्रजापतिसुतवेषाढ्यायै नमः ॐ सुमबाणेक्षु नमः नित्ययौवनमाङ्गल्यमङ्गलायै महा। नमः महा। ॐ महादेवरतौत्सुक्यमहादेव्यै नमः महा। इति श्रीललितादेवी अष्टोत्तरशतनामावली सम्पूर्णम् ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్